नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः तमर्जुने च व्यक्तकेनाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च गर्भभिष्टाय च नमो मेढुष्टमाय चेतुमते च नमो ह्रस्वाय च वामनाय च नमो दुहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवेशाजिराय च नमः शीघ्राय च शैभ्याय च नम ऊर्म्याय च वस्रम्याय च नमः श्लोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सौभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च कल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आयुर्वेदाय च आयुर्धाय च